नाभ्यायासीदन्तरिक्षगङ्गशीर्षोद्योः समवर्ततः पदभ्यां भूमिर्दिशः तथा लोकान् अकल्पयन्नः अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञान वैराग्य महादेवी भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वर बान्धवश्च शिवभक्तश्च स्वदेशे भो नेत्र्यं सुराखंड खाद्यानि दधिक्षीरघृतानि च आरम्भचे भोजं च नैवेद्यं निवेदयामि द्वितीयमस्तु गोविंदम तुभ्यमेव समर्पयेत् आशीषं गो भूत्वा प्रसीद परमेश्वर या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः।